सोमो वा एतस्य राज्यमादत्ते यो राजा सन्राज्यो वा सोमेन यजते देवसुवामेतानि हवीगुंहि भवन्ति एतावन्तो वै देवानागुं सवाः तयेवास्मै सवान् प्रयच्छन्ति तयेनं पुनः सुवन्ते राज्याय देवसु राजा भवति। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वाग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोर आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति योमुष्यतपद आयतनं वेद आयतनवान् भवति आपो वामुष्यतपद आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्य आयतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्य आयतनम् आयतनवान् भवति एवं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यः संवत्सरस्य आयतनं वेद आयतनवान् भवति आपो वै संवत्सरस्य आयतनम् आयतनवान् भवति एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसक्यसायिने नमः वयं वै श्रवणाय कुर्महे समय कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञत्वं वषट्कारत्वम् इन्द्रत्वं रुद्रत्वं विष्णुत्वं ब्रह्मत्वं प्रजापति त्वं तथा पापो ज्योतिरसमृतं ब्रह्म भूर्भुवः न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसो परेण नागन्निहितं गुहायां विभ्राजते तत्यतया विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोग यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृत परिमुच्यन्ति सर्वे दरं विपापं परमेत्मभूतं यत्पुण्डरीकं पुरमध्यदगच्छं तत्रापि रङ्गगणं विजगतस्मिनेदं तत्तदुपास्तव्यं यो वेदादुत्तरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परत्वमहेश्वरः पुष्पाञ्जलिं समर्पयामि। हरिः ओं अग्निमीले पुरोहितं यज्ञस्य देवमृत्युजं अवतारं रत्नधातमं हरिः ओं इषेत्वार्जेत्वा वायवस्स देवो वस्विदा नायाहिविते ज्ञानाह्व्यदातये निहोता सत्सिबरेषि हरिः ओं शन्नो देवीर्भिट्टयापो भवन्तु पीतये संज्ञार्भित्रवन्तु नः अथातो दुर्षुपूर्णमासो व्याख्यास्यामः प्रातरग्निहोत्रं हुत्वा अन्यमाहोनीयं वृणीय अन्येनन्वा दधाति नगदप्रियान्यमग्निं वृणयति स्वस्ति प्रजाभ्यः परिपालयन्तु न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनः भवन्तु प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः
गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु शास्त्रसुधा जलते महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं शरणं भव शङ्कर देशिक मे शरणम् करुणावरुणालय पालय मां भवसागर दुःखविदो न हृदम् रचया किल दर्शन तत्त्वविदं भव शङ्कर देशिक मे शरणम् भवता जनता सुहिता भविता निच बोध विचारण चारुमते कलयेश्वर जीव विवेकविद भव शङ्कर देशिक मे शरणम् भवयेव भवानिति मे नितरा समजायत चेतसि कौतुकिता मम वारय मोह महाजलधि भव शङ्कर देशिक मे शरणम् सुकृतेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता अतिदीनमिमं परिपालय मां भव शङ्कर शिख मे शरणम् यगङ्गवपुङ्गवकेतनते समतामयतां न हि कोऽपि सुधीः शरणागतवत्सलतत्त्वनिधे भव शङ्कर देशिक मे शरणम् दानमया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो कृतमेव विधेहि कृपां सहजा भव शङ्कर देशिक मे शरणम् पुराणानाम् शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं त्रिभाष्यकृतं वन्दे भगवन्तौ पुनः पुनः समारम्भां शङ्कराचार्यमध्यमां मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् सिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम् गुरुर्विष्णुर्गुरुर्देवो महेश्वरः श्रीगुरवे नमः सर्वलोकानां भिषजे भवरोगिणां प्रिय सर्वविद्यानां श्रीगुरवे नमः भूमण्डलालङ्कारत्रयस्त्रिंशत्कोटिदेविदासेविद श्रीकामाक्षी देवी सना श्रीमदेकाम्रनाथ श्रीमहादेवी सनाथ श्रीहस्तिगिरिनाथ साक्षात्कार परमाधिष्ठान सत्यव्रतनामाङ्कित काञ्ची दिव्यक्षेत्रे शारदा मठसुस्थितानाम् अतुलतुदारसमाधुर्य कमलासनकामिनी धम्मिल्ल सम्पुल्लमल्लि मालिका निश्चन्दमकरन्दझरी सौवन् वाङ्निकम्भ विजृम्भणानन्द तुन्दलितमनेशमण्डलानाम् अनवरदाद्वैतविद्याविनोदर्शिकाणाम् निरन्तरालङ्कृतीकृत शान्तिदान्तिभूम्ना सकलभुवनचक्रप्रतिष्ठापक श्रीचक्रप्रतिष्ठा विख्यात यशोऽलङ्कृतानाम् निखिलपाषण्डषण्डकण्डघोद्घाटनेन विशदि वेदान्तमार्गषण्मदप्रतिष्ठापकाचार्याणाम् श्रीमत्परमहंस परिव्राजकाचार्यवर्य श्रीमज्जगद्गुरु पादाचार्याणाम् अधिष्ठासने सिंहासनाभिषिक्त श्रीमच्चन्द्रशेखरेन्द्र सरस्वतीन्द्राणाम् अन्तेवादिवर्य श्रीमज्जयेन्द्र सरस्वती श्रीपादानाम् तदन्तेवादिवर्य श्रीमच्छङ्करविजयेन्द्र अष्टाङ्गमः यामः